ഓം നമോ വെങ്കടേശാ അന്തരിക്ക് നമസ്കാരം ഈഡി ദേയ അഷ്ടുരുമൂർത്തിനന്ദവിഗ്രഹം നിർവികല്പം നിരാബാധം ദത്തമാനന്ദമാസേ योगातीतं गुणातीतं सर्वरक्षाकरं विभुं सर्वदुःखहरं देवं दत्तमानन्दमाश्रये अवधूतं सदा ध्यानम् औदुम्बरशुशोभितम् अनघा देवं दत्तमानन्दमाश्रये निराकारं निराभासं ब्रह्मविष्णुशिवात्मकं निर्गुणं निष्कलं शान्तं दत्तमानन्दमाश्रये अनसूयासुतं देवम् अत्रिवंश्यकुलोद्भवं दिगम्बरं महातेजं दत्तमानन्दमाश्रये सह्याद्रिवासिनं दत्तम् आत्मज्ञानप्रदायकम् अखण्डमण्डलाकारं दत्तमानन्दमासे पञ्चयज्ञप्रियं देवं पञ्चरूपशुशोभितं गुरुपरं परं वन्दे दत्तमानन्दमासे दत्तमानन्दाष्टकं यः पठेत् सर्वविद्या जयं लभेत् दत्तानुग्रहफलम् प्राप्तं दत्तमानन्दमाश्रये एककालम् द्विकालं वा त्रिकालं यः पठे पठेन्नरः सर्वसिद्धिमवाप्नोति श्रीदत्तः शरणम् मम ఇది దత్తాత్రేయ అష్టకం సంపూర్ణం ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు